वर्षीया तनया सुखासन्दे उपविश्य एकेन हस्तेन कुर्कुरिकां खादति, अपरेण हस्तेन चलभाषं चालयति। तनये सत्वरं क्रीडनाय आगच्छ, बहिः खेलाम। अहं गृहे एव खेलामि। किं खेलसि? एतस्मिन् चलभाषे यष्टिकन्दुकक्रीडा, पादकन्दुकक्रीडा, वाहनक्रीडा, पत्रक्रीडा, चतुरङ्गक्रीडा इत्यादयः सर्वाः क्रीडाः सन्ति। क्रीडाङ्गणं गत्वा खेलनस्य आवश्यकता एव नास्ति। अहं न गच्छामि। एतस्यां क्रीडायाम् एषः सैनिकः मृतः, अपरः च मरणीयः। सर्वे सैनिकाः मृताः। हे जितं मया। खेलः समाप्तः। अम्ब, बुभुक्षिता अस्मि। तनये, मम चलभाषे एतानि छायाचित्राणि पश्य। मातः, पित्सा, पावभाजी, सिझलर्स इत्यादीनि खाद्यानि दृष्ट्वा लालयितं मे मुखं। कृपया किमपि यच्छतु। चलभाषे दृष्टवती खलु? अधुना खाद्यपदार्थानाम् आवश्यकता एव नास्ति। अहं न यच्छामि। चलभाषे भोजनं दृष्ट्वा बुभुक्षा शान्ता कथं भवेत्? यदि एतत् सत्यं तर्हि कथं न जानासि यत् चलभाषेन क्रीडित्वा व्यायामः न भवति, स्वास्थ्यरक्षणं न भवति। परं मातः, मह्यं रोचते तत् चलभाषेन क्रीडानं। तनये, यद् यद् रोचते तत् सर्वं स्वास्थ्यकरं, हितकरम्, आरोग्यपूर्णं न भवति। सम्यक् क्रीडा, पौष्टिकम् अन्नं, रात्रौ निद्रा आरोग्याय भवति। चलभाषे आभासात्मक विश्वं, न वास्तवम्। तर्हि किं चलभाषस्य उपयोगः एव न करणीयः? तथा न, आवश्यकतानुसारं योग्यः उपयोगः करणीयः एव, किन्तु सर्वत्र वर्जेत्। आं मातः, इतः परं चलभाषस्य योग्यम् उपयोगं करोमि।